श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्मात्रैलोक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं
पुंसां भाष्याचैलक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भाष्याचैलक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भाष्याचैलक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भाष्याचैलक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भाष्याचैलक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भाष्याचैलक्यपावनम् श्रीकरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भाष्याचैलक्यपावनम्